नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखवार्ताः। तिरुवनन्तपुरतः अदृष्टानां तस्मिति इति नामका बालिकायै बहुषु स्थानेषु अन्वेषणम् अनुवर्तते। कन्याकुमारीस्थाने विद्यमान अन्वेषणं समापितम् अभवत्। अन्वेषणे आशयभ्रमः वर्तते। पोलैण्ड् देशं യുക്രൈൻ देशं च सन्दर्शनाय प्रधानमन्त्री नरेन्द्रमोदी यात्रां कृतवान्। 45 वर्षेभ्यः परं प्रथमतया भारतीयप्रधानमन्त्री पोलैण्ड् देशं सन्दर्शनं करोति। राज्यसभा निर्वाचनार्थं नामाङ्कनपत्राणि समर्पयित्वा केन्द्रमन्त्री जॉर्ज कुरियन् सः मध्यप्रदेशात् प्रतियोगं करिष्यति। गतदिने तस्य स्थानार्थित्वं प्रख्यापितम् आसीत्। वार्ताः विस्तरेण। तिरुवनन्तपुरतः अदृष्टानां तस्मिति इति नामकबालिकायै बहुषु स्थानेषु अन्वेषणम् अनुवर्तते। कन्याकुमारीस्थाने विद्यमान अन्वेषणं समापितम् अभवत्। अन्वेषणे आशयभ्रमः वर्तते। परिशोधना चेन्नई नगरं तद्वत् अन्य रेल्वे निस्थानकं प्रति व्यापयिष्यति। पोलैण्ड् देशं യുക്രൈൻ देशं च सन्दर्शनाय प्रधानमन्त्री नरेन्द्रमोदी यात्रां कृतवान्। 45 वर्षेभ्यः परं प्रथमतया भारतीयप्रधानमन्त्री पोलैण्ड् देशं सन्दर्शनं करोति। द्वयोः राष्ट्रयोः दृढनयतन्त्रबन्धं दृढीकर्तुम् एतत् सन्दर्शनं सहायकं करिष्यति इति प्रधानमन्त्री नरेन्द्रमोदी व्यक्तम् अकरोत्। मोरार्जी देशाई वर्यात् परं 45 वर्षाणि यावत् कोऽपि भारतीयप्रधानमन्त्री पोलैण्ड् सन्दर्शनं न अकरोत्। वर्षेभ्यः परम् इदं प्रथमतया भारतीयप्रधानमन्त्री पोलैण्ड् सन्दर्शयति। उभयोः राष्ट्रयोः नयतन्त्रबन्धस्थापनायाः 70-वार्षिक आघोषे नरेन्द्रमोदी भागं गृहीष्यति। पोलैण्ड् राष्ट्रपति अन्राड् सेबास्टियन् डूड्, प्रधानमन्त्री डोनाल्ड् ट्रम्प् च नरेन्द्रमोदी उभयकक्षचर्चा करिष्यताम्। पोलैण्ड् राजधान्यां वार्सोयोः भारतीयसमूहं प्रधानमन्त्री अभिसम्बोधना करिष्यति। मध्य यूरोपीय प्रधान आर्थिक सहयोगिना पोलैण्ड् नयतन्त्रबन्धं वाणिज्यव्यवस्थाय प्रतिरोधमेखलानां सहकरणं च दृढीकरिष्यति इति नरेन्द्रमोदी व्यक्तयत्। 23 दिनाङ्के प्रधानमन्त्री नरेन्द्रमोदी യുക്രൈൻ सन्दर्शयति। राष्ट्रपतिः व्लाडिमिर् सेलेन्स्किन् क्षणं स्वीकृते प्रधानमन्त्री യുക്രൈൻ गच्छति। राष्ट्रयोर्मिताः नयतन्त्रबन्धं स्थाप्य 30 वर्षेषु इदं प्रथमतया भारतीयप्रधानमन्त्री യുക്രൈൻ सन्दर्शयति। राजधान्यां कीवे सेलेन्स्किना नरेन्द्रमोदी उभयकक्षीयचर्चा करिष्यति। समीपकाले रूसी प्रतिकारिणां नरेन्द्रमोदी मेलनम् अकरोत्। യുക്രൈൻ റഷ്യ യുദ്ധം ചർച്ചായ പരിഹാരണായ इति नयं स्वीकरोत् भारतम्। वार्तादलं जनं। भारतं सन्दर्शनाय ऐच्छन् ओमानेभ्यः कर्शननिर्देशैः भारतस्थ ओमान् स्थानपति कार्यालयं भारतं प्रति यात्राः सुगमं कर्तुम् आवश्यकम् अनुसृत्य प्रवेशनपत्रं स्वीकुर्यात् इति राजदूतकार्यालयं निर्देशम् अददात्। प्रवेशनपत्रकालावधि परं दण्डधनं विधास्यति। भारतं टूरिस्ट मेडिकल स्टूडेंट प्रवेशनपत्राणि ओमानेभ्यः अनुवदन्ति। विसा प्रदानकाले एव कालावधिं च मुद्रयति। राज्यसभा निर्वाचनार्थं नामाङ्कनपत्राणि समर्पयित्वा केन्द्रमन्त्रिः जॉर्ज कुरियन् सः मध्यप्रदेशात् प्रतियोगं करिष्यति। गतदिने तस्य स्थानार्थित्वं प्रख्यापितम् आसीत्। ज्योतिरादित्य सिन्धियाया लोकसभा निर्वाचनेन राज्यसभास्थानं त्यक्ते स्थाने भवति। जॉर्ज कुरियन् इत्यस्य स्थानप्राप्तिः मुख्यमन्त्री मोहन यादव, भाजपा मध्यप्रदेश राज्याध्यक्षः VT शर्मा इत्यादि नेतॄणां सान्निध्ये आसीत्। पत्रिका समर्पणम्। माता अमृतानन्दमयी देवी जपान् राष्ट्रं सन्दर्शयत्। एम्ब्रेस् द वेल्ड् 24-द्विसहस्रनाम संघटितः कार्यक्रमः जपान् राष्ट्रस्थ भारतीयस्थानपति CB जॉर्ज उद्घाटनम् अकरोत्। दिनत्रयात्मक कार्यक्रमाय माता अमृतानन्दमयी देवी जपान् प्राप्तवती। अनेकानां भागभागित्वेन सम्पन्ने एम्ब्रेसिंग द वर्ल्ड 2024 कार्यक्रमे जपान् राष्ट्रस्थ राजदूतः CB जॉर्ज उद्घाटनभाषणम् अकरोत्।
ध्यानं, चर्चा, भजन, दर्शनं, विश्वसमाधान प्रार्थनादिषु कार्यक्रमेषु अनेकाः भागमभजन्। जपान् राष्ट्रस्थ भारतीय स्थानपति कार्यालयं माता अमृतानन्दमयी सन्दर्शयेत्। स्थानपति सिबि जॉर्ज पत्नी जोय्सी सिबि च मातरं स्वागतीकुरुताम्। मात्रा सह सन्यासिवर्याः च सन्दर्शनं कृतवन्तः। वार्तादलं जनम्। राज्ये प्रचण्डवृष्ट्या व्यापकनाशनष्टानि अभवत्। दक्षिण मध्यकेरळेषु असामान्यवायुः प्रवहति स्म। तिरुवनन्तपुरम् एर्णाकुलं रेल मार्गे वृक्षाः पतिताः इति कारणेन रेल सेवायां विलम्बः अभवत्। अनेकस्थानेषु ऋकेषु उपरि वृक्षाः पतिताः, येन महती वृक्षक्षतिः अभवत्। करुवन्नूर धन आरोपण विषयस्य द्वितीयघट्टकोश आरोपण पत्रसमर्पणं विलम्बं भविष्यति। ईडी विभागस्य उन्नतस्थाने अन्वेषण उद्योगस्थानं स्थानं चलनं तद्वत् विषयमिदं सम्बन्धि बहूनां प्रश्नकरणं च आरोपणपत्रस्य समर्पणस्य विलम्बकारणं भवति। दोषपत्रसमर्पणाय अन्वेषणसङ्घं सिद्धताम् आप्नुवन् काले अन्वेषण उद्योगस्थानां परिवर्तनं जातं। स्वाभाविकस्थलपरिवर्तनस्य अङ्गताय करुवन्नूर अभियोगस्य दायित्वं निर्वहन् डेप्यूटी डायरेक्टर प्रशान्त कामरां, डेल्ही हेड ऑफ तथा चेन्नई यूनिट डेप्यूटरी डायरेक्टर पी राधाकृष्णन् कोच्चि सेनल ऑफीस् प्रति च परिवर्तयत्। सप्ताहद्वयात् परं कोच्चि आगतः पी राधाकृष्णन् पूर्वनयतन्त्र अनुवर्णनायाम् अन्वेषणम् अकरोत्। कोच्चि असिस्टेण्ट् डायरेक्टरेट् पदवीं निर्वहन् काले राधाकृष्णन् स्थाने उत्तीर्णताय चेन्नई मध्ये नियुक्तिम् अकरोत्। आद्यघट्ट अन्वेषणपठनं सन्देहग्रस्तानां पट्टिका सप्तनिर्माणं च करोति। अन्वेषणसङ्घम् अन्वेषण उद्योगस्थानां स्वपरिवर्तनानि साक्ष्यं च प्रमाणशेखरणं पूर्तीकरणीयं। करुवन्नूर सङ्घं भूतपूर्वमन्त्री डॉक्टर തോമസ് ഐസക് विरुद्धम् अन्वेषणं प्रचलति। किफ्बी मुख्यपोषकाः निबन्धाः हैरिच् अनेकाः सहकरणसङ्घवञ्चनाः ईडी अन्वेषणं परितो वर्तते। 13-द्विसहस्रतमे वर्षे नवम्बर् मासे कलूर् MPLA न्यायालये आद्यघट्टदोषणापत्रम् ईडी समर्पयत्। 12,000-पुटदोषपत्रे 50 व्यक्तयः अन्तर्भूत 50 भूतकाः आसन्। 4 बन्धने वर्तन्ते। भूतपूर्वमन्त्री AC मोइदीन्, CPM तृशूर् जनपद सेक्रेटरी MM वर्गीस्, संस्थान सेक्रेटरियेट् अङ्गाः PK बिजु च प्रश्नकरणविधेयाः जाताः आसन्। वार्तादलं जनम्। राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय समन्वय बैठक ऑगस्ट मासस्य 31 सेप्टेम्बर् मासस्य प्रथम द्वितीय दिनेषु पालक्काड् जनपदे भविष्यति। सरसंघचालक डॉक्टर मोहन भागवत, सरकार्यवाह दत्तात्रेयो सबाळे, अन्ये प्रमुखाः च नेतृत्वं कुर्वन्ति। अस्मिन् बैठक कार्यक्रमे संघस्य 32 विविधक्षेत्रे संघटनाः भागं स्वीकरिष्यन्ति। वार्तासंस्कृतम् अत्र सम्बन्धिते। अग्रिमवार्तासंस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनntv.com सन्दर्श्यतां। शुभं भूयात्।